माता सरस्वती यथा गन्तु यज्ञम् भवन् देवे जुदुषाना घृता चेशक्मान् नो वाचमुषते शृणोतु दशपेयः दशपेयो भवति दशपेय इति दशपेयः भवति शतम् ब्राह्मणाः पिबन्धे भार्गवः भार्गवो होता भवति श्रायन्तीयम् ब्रह्मसामम् भवति नित्यं वेद्यं वेद्यं वित्तं वित्तं वेद्यमविन्दं दाविन्दं दवेद्यं वित्तं वित्तं वेद्यमविन्दं वेद्यमविन्दं दाविन्दं दवेद्यं वेद्यमविन्दं तदत्तदविन्दं दवेद्यं वेद्यमविन्दं तदत् अविन्दं तदत्तदविन्दं दाविन्दं तदत्वेदस्य वेदस्य तदविन्दं दाविन्दं तदत्वेदस्य वेदस्य दत्तवेदस्य वेदत्वं धम्मादयत्थं बर्हिष्यस्मिन्नस्मिन् बर्हिषमादयत्थं बर्हिषमादयत्थं मादयत्थं बर्हिषमादयत्थमक्षेरग्नेर्मादयन् देवेषु देवेषु यज्ञ स्वाहा स्वाहा यज्ञं देवेषु देवेषु यज्ञ स्वाहा यज्ञ स्वाहा स्वाहा यज्ञ स्वाहा वाचि वाचि स्वाहा यज्ञ स्वाहा वाचि भाति भाति स्वाहा स्वाहा भाति स्वाहा स्वाहा भाति स्वाहा स्वाहा भाति स्वाहा वाचि स्वाहा स्वाहा वाचि वाचि स्वाहा वाचे वाचे स्वाहा वाचि वाचि स्वाहा वाचे वाते वाते स्वाहा स्वाहा वाते धा धा वाते स्वाहा स्वाहा वाते धा